दशरथः पुत्रः रामः। दशरथः पुत्रः रामः। रामः पुत्रः लवः। लवः। रा शिवः पुत्रः गणेशः। उत्तमम्। अर्जुनः पुत्रः अभिमन्युः। उत्तमम्। भीमः पुत्रः घटोत्कचः। उत्तमम्। दशरथः पुत्रः रामः। दशरथः पुत्रः रामः। दशरथस्य पुत्रः रामः। दशरथः दशरथस्य दशरथस्य पुत्रः रामः। भीमः पुत्रः घटोत्कचः। भी भीमस्य पुत्रः घटोत्कचः। उत्तमम्। दशरथः दशरथस्य भीमः भीमस्य शिवः शिवस्य वसुदेवः वसुदेवस्य उत्तमम्। कृष्णः कृष्णस्य रावणः रावणस्य गोपालः गोपालस्य मेषः उमेशस्य राजेन्द्रः राजेन्द्रस्य गोपालः गोपालस्य उत्तमम्। बालकः बालकस्य बालिका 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 बालिकायाः सीता सीतायाः सीता सीतायाः राधा राधायाः उमा उमायाः गोपिका गोपिकायाः शारदा शारदायाः पार्वती पार्वत्याः पार्वती पार्वत्याः पार्वत्याः जननी जनन्याः उत्तमम्। गौरी गौर्याः उत्तमम्। वीणा वीणा वीणायाः उत्तमम्। सरस्वती सरस्वती सरस्वत्याः पार्वती पार्वती पार्वत्याः पार्वत्याः गौरी गौर्या गौर्याः जननी जनन्याः जानकी जानक्याः उत्तमम्। रामः रामः रामस्य गोपालः गोपालस्य पुस्तकं पुस्तकस्य मन्दिरं मन्दिरस्य भवनं भवनस्य पुस्तकं पुस्तकस्य उत्तमम् उत्तमम्। दशरथः पुत्रः रामः। दशरथस्य पुत्रः रामः। उत्तमम्। भीमः पुत्रः घटोत्कचः। भीमस्य पुत्रः घटोत्कचः। भीमस्य पुत्रः घटोत्कचः। शिवः पुत्रः गणेशः। शिवस्य पुत्रः गणेशः। वसुदेवः पुत्रः कृष्णः। वसुदेवस्य पुत्रः कृष्णः। कृष्णः पुत्रः प्रद्युम्नः। कृष्णस्य पुत्रः प्रद्युम्नः। रावणः पुत्रः मेघनाथः। रावणस्य पुत्रः मेघनाथः। उत्तमम्। रामः जनकः दशरथः। रामस्य जनकः दशरथः। उत्तमम्। घटोत्कचस्य जनकः भीमः। उत्तमम्। गणेशस्य जनकः शिवः। उत्तमम्। कृष्णस्य जनकः वसुदेवः। उत्तमम्। प्रद्युम्नस्य जनकः कृष्णः। मेघनादस्य जनकः रावणः। उत्तमम्। परशुरामः शिष्यः कर्णः। परशुरामः
शिष्यः कर्णः परशुरामस्य शिष्यः कर्णः परशुरामस्य शिष्यः कर्णः द्रोणाचार्यस्य शिष्यः एकलव्यः रामकृष्णस्य शिष्यः विवेकानन्दः वसिष्ठस्य शिष्यः रामः बलरामस्य शिष्यः दुर्योधनः आदिशङ्करस्य शिष्यः पद्मपादः उत्तमम् शाकुन्तलं लेखकः कालिदासः शाकुन्तलस्य लेखकः कालिदासः रामायणं लेखकः वाल्मीकिः रामायणस्य लेखकः वाल्मीकिः उत्तमम् महाभारतस्य लेखकः व्यासः पुराणस्य लेखकः व्यासः अर्थशास्त्रस्य लेखकः चाणक्यः पञ्चतन्त्रस्य लेखकः विष्णुशर्मा उत्तमम् उत्तमम् गंगा पुत्रः भीष्मः गंगायाः पुत्रः भीष्मः गंगापुत्रः भीष्मः गंगायाः पुत्रः भीष्मः उत्तमम् सुमित्रायाः पुत्रः लक्ष्मणः उत्तमम् सीतायाः पुत्रः लवः उत्तमम् उमायाः पुत्रः गणेशः उत्तरायाः पुत्रः परीक्षितः शकुन्तलायाः पुत्रः भरतः उत्तमम् उत्तमम् सरस्वती पुत्रः कालिदासः सरस्वत्याः पुत्रः कालिदासः सरस्वती सरस्वत्याः सरस्वती सरस्वती सरस्वत्याः पुत्रः कालिदासः उत्तमम् जानक्याः पुत्रः लवः हम्म, देवक्याः पुत्रः कृष्णः पार्वत्याः पुत्रः गणेशः कुन्त्याः पुत्रः कर्णः कैकेय्याः पुत्रः भरतः उत्तमम् रामः रामस्य कृष्णः कृष्णस्य गोपालः गोपालस्य सीता सीतायाः राधा राधायाः पुस्तकं पुस्तकस्य मन्दिरम् मन्दिरस्य उत्तमम् उत्तमम्